श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री विष्णुपूजा स्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थ मोङ्कारारव्यं योगिहृद्व्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कल्पद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्वित पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मीधरणी समन्वित ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्य पादारविन्दाम्बुजसन्निभाङ्ग अर्ध्यं गृहाणाश्रितपारिजात श्रिया सहाम्भोजदलायताक्ष तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्र राकेन्दुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसंस्थे सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदी प्रवाह मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भोघनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समुद्भूतं देवर्षिपितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डलसङ्काशं सर्वदेव प्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहार माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि। गृहाण परमेश्वर। इक्षुदण्ड समुद्भूत दिव्य शर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदर प्रावरणं गृहाण मायाबलप्रावृत दिव्यरूप सुवर्णतन्तोद्भव यज्ञसूत्रं मुक्ताफलस्यूतमनेकरत्नं गृहाण तद्विप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिका कर्दम चन्दनानि काश्मीर संयोजित गन्धधाषारः विलेपनं स्वीकुरु देवदेव श्रीदेव विवक्षोज विलेपनाङ्ग श्रीगन्धं चन्दनोमिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिका वकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासि मुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तम। श्रीखण्डलाक्षासितकाष्ठदिव्य कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दन देवदारु मानसी नखं शैलजपूतिकाश्च काला गुरुप्रचुरगुग्गुलगन्धरूपैर्नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यनानान्। स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सोपं सद्यस्तप्तघृतं दधि मया समर्पितं सर्वं संगृहाण श्रिया सह। सौवर्णस्थालीमध्ये मणिगणखचिते गोघृताक्तागन् सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान्न परिमित महाचोष्यमन्नं निधाय नानाशाकैरुपेतं दधि सुमधुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रपर्णैः सुशङ्खचूर्णैर्धनसास्रमिश्रैः मयार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुदा गृहाण। नीराजनं स्वीकुरु देवदेव नीलोत्पलश्रीकरनीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराक्ष प्रसन्नकल्पद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि च जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मामत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचिन्त्य देवेश यथेच्छसि तथा कुरु। भूमौस्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीविष्णुपूजास्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थ मोङ्कारारव्यं योगिहृद्व्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कल्पद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्वित पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनःसमेतं गृहाणलक्ष्मीधरणी समन्वित ब्रह्मेन्द्ररुद्राग्निमुनीन्द्रसेव्य पादारविन्दाम्बुजसन्निभाङ्ग अर्ध्यं गृहाणाश्रितपारिजात श्रिया सहाम्भोजदलायताक्ष तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्र राकेन्दुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसंस्थे सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योत्तनदीप्रवाह मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भोघनसारयुक्तं। श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनो समुद्भूतं देवर्षिपितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डलसङ्काशं सर्वदेव प्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहार माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूप। सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्योतमनेकरतनं गृहाण तद्विप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धधाषारैः विलेपनं स्वीकुरु देवदेव श्रीदेव विवक्षोज विलेपनाङ्ग। श्रीगन्धं चन्दनोमिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिका वकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तम। श्रीखण्डलाक्षासितकाष्ठदिव्य कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दन देवदारु मानसीनखं शैलजपूतिकाश्च काला गुरुप्रचुरगुग्गुलगन्धरूपैर्नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यनानान्। स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सोपं सद्यस्तप्तघृतं दधि मया समर्पितं सर्वं संगृहाण श्रिया सह। सौवर्णस्थालीमध्ये मणिगणखचिते गोघृताक्तागन् सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान्न परिमित महाचोष्यमन्नं निधाय नानाशाकैरुपेतं दधि सुमधुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रपर्णैः सुशङ्खचूर्णैर्धनसास्रमिश्रैः मयार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुदा गृहाण। नीराजनं स्वीकुरु देवदेव नीलोत्पलश्रीकरनीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराक्ष प्रसन्नकल्पद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणा पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः। त्राहि मां कृपया देव शरणागतवत्सल, अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि च जानामि विसर्जनं, पूजां चैव न जानामि क्षमस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन, यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया, दासोऽयमीति मामत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति सञ्चिन्त्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं, त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च, आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि, पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं, नवमं भालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्, संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीविष्णुपूजास्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं, लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं, वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं, मायापुरे हृदयपङ्कजसन्निविष्टं, श्रद्धानदी विमलचित्तजलाभिषिक्तं, नित्यं समाधिकुसुमेरपुनर्भवाय, ज्योतिषान्तं सर्वलोकान्तरस्थ मोङ्कारारव्यं योगिहृद्व्यानगम्यं, साङ्गं शक्तिं सायुधं भक्तसेव्यं, सर्वाकारं विष्णुमावाहयामि। कल्पद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं, विचित्रवस्त्रावृतमच्युतप्रभो गहाणलक्ष्मीधरणी समन्वित, पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं, पाद्यं प्रदास्ये सुमनः समेतं, गृहाणलक्ष्मीधरणी समन्वित, ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्य, पादारविन्दाम्बुजसन्निभाङ्ग, अर्ध्यं गृहाणाश्रितपारिजात, श्रिया सहाम्भोजदलायताक्ष, तीर्थोदकं गाङ्गमिदं हि विष्णो, त्रिविक्रमानन्तमया निवेदितं, दध्याज्ययुक्तं मधुपर्कसंज्ञं, गृहाण देवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्र राकेन्दुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसंस्थे सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदी प्रवाह। मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भोघनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समुद्भूतं देवर्षिपितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डलसङ्काशं सर्वदेव प्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहार माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूप। सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्योतमनेकरतनं गृहाण तद्विप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धधासारैः विलेपनं स्वीकुरु देवदेव श्रीदेव विवक्षोजविलेपनाङ्ग। श्रीगन्धं चन्दनोमिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिकावकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासि मुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तम। श्रीखण्डलाक्षासितकाष्ठदिव्य कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दनदेवदारु मानसीनखं शैलजपूतिकाश्च काला गुरुप्रचुरगुग्गुलगन्धरूपैर्नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यनानान्। स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सोपं सद्यस्तप्तघृतं दधि मया समर्पितं सर्वं संगृहाण श्रिया सह। सौवर्णस्थालीमध्ये मणिगणखचिते गोघृताक्तागन् सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान्न परिमित महाचोष्यमन्नं निधाय नानाशाकैरुपेतं दधि सुमधुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो। मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रपर्णैः सुशङ्खचूर्णैर्धनसास्रमिश्रैः मयार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुदा गृहाण। नीराजनं स्वीकुरु देवदेव नीलोत्पलश्रीकरनीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराक्ष प्रसन्नकल्पद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववरप्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि च जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मामत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति सञ्चिन्त्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद् गणपतिस्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीविष्णुपूजास्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थ मोङ्कारारव्यं योगिहृद्व्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कल्पद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युतप्रभो। गहाणलक्ष्मी धरणी समन्विता पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाणलक्ष्मी धरणी समन्विता। ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्य पादारविन्दाम्बुजसन्निभाङ्ग अर्ध्यं गृहाणाश्रितपारिजात श्रिया सहाम्भोजदलायताक्ष तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथाक्रमेण। आकल्पसंशोभितदिव्यगात्र राकेन्दुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसंस्थे सुवासितैर्देव सुमन्त्रपूतैः मयार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठ्योतनदीप्रवाह। मन्दाकिनी जुह्नुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भोघनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समुद्भूतं देवर्षिपितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डलसङ्काशं सर्वदेव प्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहार माज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधिसमुत्पन्नं पीयूषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायाबलप्रावृतदिव्यरूप। सुवर्णतन्तोद्भवयज्ञसूत्रं मुक्ताफलस्योतमनेकरतनं गृहाण तद्विप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धधाषारैः विलेपनं स्वीकुरु देवदेव श्रीदेव विवक्षोज विलेपनाङ्ग। श्रीगन्धं चन्दनोमिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिका वकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मयार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकं माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्मयोः अङ्गुलीमुद्रिकाश्चैव गृहाण पुरुषोत्तम। श्रीखण्डलाक्षासितकाष्ठदिव्य कर्पूरकाला गुरुकर्दमानि स्वचोरकाचन्दन देवदारु मानसीनखं शैलजपूतिकाश्च काला गुरुप्रचुरगुग्गुलगन्धरूपैर्नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोघृतवर्तियुक्तां गृहाण लोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यनानान्। स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष्य सुभोजनं मक्षिका मशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै। तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सोपं सद्यस्तप्तघृतं दधि मया समर्पितं सर्वं संगृहाण श्रिया सह। सौवर्णस्थालीमध्ये मणिगणखचिते गोघृताक्तागन् सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान्न परिमित महाचोष्यमन्नं निधाय। नानाशाकैरुपेतं दधि सुमधुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रपर्णैः सुशङ्खचूर्णैर्धनसास्रमिश्रैः मयार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुदा गृहाण। नीराजनं स्वीकुरु देवदेव नीलोत्पलश्रीकरनीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म। पुष्पाञ्जलिं स्वीकुरु पुष्कराक्ष प्रसन्नकल्पद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि च जानामि विसर्जनं पूजां चैव न जानामि क्षमस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मामत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचिन्त्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे।